त्र्यम्बकाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय श्रीमते पथीनां पतये नमो नमो बभ्रजाय विभन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वायुस्मृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दय देवत्वीनां पतये नमो नमः कृत्स्नवीताय धावते सत्मनां पतये नमः नमः सहवानाय व्याधिनीनां पतये नमो नमः प्रभुवाय निशङ्किने स्थायूनां पतये नमो नमो निचेरमे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघागुंसद्भ्यो उष्णतां पतये नमो नमो शिवभ्यो नक्तञ्जलभ्यप्रवृन्तानां पतये नमो नमः उष्णीषिभाभ्यः स्वभावदिभ्यश्च वो नमो नमो अश्वेभ्यो शुभवलिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रिमतीभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो घ्रायेभ्यो घ्रायपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्याक्षुभगेभ्यश्च वो नमो नमो ऋषिभ्यो ऋषेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथगारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निरादेभ्यश्च वो नमो नमः इषभ्यो धन्वगभ्यश्च वो नमो नमो मृगेभ्यश्च वो नमो विदिशाय विशिष्टाय नमो पीठक्षमागेभ्यश्च नमो बृहस्पाय वामनाय नमो बृहते बृहदीकते नमो वृद्धाय संवर्धने नमो अग्र्याय प्रथमाय नमः आश्रयाय नमः शीघ्राय शीघ्राय नमः पूर्णाय संज्ञाय नमः स्रोतस्याय द्वीत्यवाय नमः आशुषेणाय दाशरथाय नमः शूराय चापभिन्दते नमो कर्मिणे च वयोधिने नमो बिल्मिने च कवचने नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रभृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च धीमते च नमस्तीक्ष्णे च वेदायुधने च नमस्तारीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः कार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च भाग्याय च नमः शिष्याय च धेन्याय च नमः श्रीहत्याय च प्रवाह्याय च नमः हेण्याय च प्रवध्याय च नमः किमोशिराय च क्षयणाय च नमः कवर्धिने सृष्ट्याय च हरित्याय च नमो लोक्याय च रत्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च वर्णशद्याय च नमो पग्रमाणाय चाभिघ्नते च नमः आकृतते च प्रक्षितते च नमो वक्तिनिकेभ्यः राधे अन्धतस्पदे दरिद्रन्तीनलोहिता येषां पुरुषाणामेषां पशूनां माधेर्मारोमो येषां किञ्चनामवत् यागे रुद्रशिवा तनोः शिवा विश्वा भेषजी शिवा रुद्रस्य भेषजी तया नो मृगजीवसे स्मृतिक्षयश्रीयाय नमसा विधेमते यरिषञ्जयोष्टमनुरायिजे पिता तदस्यावतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भगं मानौक्षन्तमुतमानौ क्षितम् मानोवधेः पितरं मोदमातरं प्रियामानस्तनवो रुद्रवीरिषः मते गोघ्नमुतपूरुषघ्ने क्षयद्वीराय सुन्नमस्मे अस्तु रक्षागणो हेतयोन्यमस्मन्निवन्तु ताः सहस्राणि सहस्रधा बाहुवो स्वहेतयः शासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा
येषामन्नं वातो वर्षमिषवस्तेभ्यो दशप्राचीर्दशदक्षिणादशप्रदीचीर्दशोदीचीर्दशोत्थास्तेभ्यो नमस्ते नामृणयन्तु धेयं विष्णो यष्टनोग्रेष्टितं भोजं मे दधामि प्रियं विरामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्